कुत्र प्राप्नोति? फलम् अतीव मधुरम् अस्ति। अद्य पर्यन्तम् अहं तावत् रुचिः न स्वादितवती एव। एकः बालः मम आप्तमित्रः अस्ति। सः प्रतिदिनं मह्यं फलं ददाति। उत्तमं। फलम् एव तावत् रुचिः अस्ति चेत् तानि फलानि प्रतिदिनं खादितुं भवतः मित्रस्य हृदयं यावत् सुस्वादं भवति। कृपया मम कृते भवतः मित्रस्य हृदयं प्राप्नोतु। अहं तत् हृदयं खादामि चेत् अधिककरुणा अमृता च भविष्यामि। प्रिये, तादृशी मा वदतु। सः मम भ्राता एव अस्ति। अतः तस्य वदं न करिष्यामि। तव प्रायः सुन्दरी महिला भवति। अतः एव त्वं सर्वदा बहुकालं तस्याः सह यापयसि। प्रिये, किमर्थं कुप्यति? अहं भवत्याः विनम्रसेवकः अस्मि। अपि भवत्याः आज्ञान् सर्वदा अहम् अनुसरामि। मयि तव अनुरागः अस्ति चेत् किमर्थं हृदयं न मारयसि? किमर्थं तस्य हृदयं न प्राप्नोसि? यदि हृदयं न प्राप्नोसि तर्हि अहम् उपवासं कृत्वा दिनं गच्छामि। पश्यन्तु, सः अतीव विनम्रतया भवती इति वदति। सा तु मर्यादा विना स्वम् इति वदति। चिन्तितः मकरः वानरं प्रति गतवान्। चिन्तितं मकरं दृष्ट्वा वानरः एतत्, भवान् किमर्थं विलम्बेन आगतः? अपि च हर्षितः नास्ति, कारणं किम्? भो मित्र, मम भार्या अधुना कुपिता। सा उक्तवती अहं कृतज्ञः अस्मि। यतः प्रतिदिनं मित्रेण अर्पितफलानि खादितवान्, परन्तु एकवारमपि भवन्तं न आमन्त्रितवान्। भवान् मया सह आगच्छन्तु। मम भार्या भवतः आगमनार्थं गृहं अलङ्कृतवती। सा कुतूहलात् गृहे प्रतीक्षां कृतवती कुर्वन्ती अस्ति। भवतः भार्या सम्यक् एव अवदत्, परन्तु मम समीपे एकः सङ्कटः अस्ति। अहं भूमौ एव वसति, परन्तु भवतः जले वसति। अतः अहं तव गृहम् आगन्तुं न शक्नोमि। अहं भवन्तम् एकं सूचनां ददामि। भवतः भार्या अत्र आनयतु। चिन्ता मास्तु भोः, अस्माकं गृहे एव अस्ति। बहु सुन्दरस्थलः अस्ति। मम उपरि उपविशतु, अहं भवन्तं नयामि। सुखेन वानरः मकरस्य पृष्ठे आरूढः अभवत्। मकरः अतिवेगेन जले गतवान्। तं दृष्ट्वा वानरः भीतः अभवत्। तदा किं भवति पश्यामः। इदानीं भवान् मम वशः। अधुना किमर्थं भवन्तं नयन् अस्मि इति ब्रवीमि। मम भार्या भवतः मधुरं हृदयम् इष्टवती। अतः भवतः हरणार्थं नयन् अस्मि। हे मित्रः, यदि तयोः एतत् एव इच्छा अस्ति, किमर्थं पूर्वमेव न अवदत्? मम हृदयं वृक्षस्य उपरि अहं स्थापितवान्। हृदयं विना इदं प्रयाणं विफलं किल। अतः अहम् इदानीं प्रत्यागतवान्। वानरं मकरः समुद्रतीरे आनीतवान्। यदि तौ तत्र गतवन्तः, तत्क्षणं वानरः
जाम्बूपादपे आरुह्य हे मूर्ख हृदयं विना कमपि जीवितः दृष्टवान् वा इदानीं त्वं निर्गच्छ कदाचित् अत्र न आगच्छ अथवा साधु इदमुच्यते न विश्वसेत् अमित्रस्य मित्रस्यपि न विश्वसेत् न विश्वसेत् अमित्रस्य मित्रस्यपि न विश्वसेत् विश्वासात् भयमुत्पन्नं मूल्यान्यपि निकृन्तति विश्वासात् भयमुत्पन्नं मूल्यान्यपि निकृन्तति समुत्पन्नेषु कार्येषु बुद्धिर्यस्य न ह्रियते समुत्पन्नेषु कार्येषु बुद्धिर्यस्य न ह्रियते स एव दुर्गं तरति जलस्थो वानरो यथा स एव दुर्गं तरति जलस्थो वानरो यथा। धन्यवाद।